यदि गुरुक्रम पारम्पर्यविहीना अस्ति गुरुः स्युः, गुरोर्लक्षणम् इत्येव आदिमान्त्यं निवेदयेत्। आदिमान्त्यविहीना अस्ति मन्त्र्या स्युः शरदभ्रवत्। तो आकार मकार अहमर्थ पर्यवसेयत्वेनैव भवति मन्त्राणां सार्थकत्वम्। यदि अहमर्थे न पर्यवस्यन्ते आत्मज्ञाने मन्त्राणां तर्हि केवलं ते तु वर्णा एव तु केवलाः। अच्छा जी, तो विवरणकारः लिखति इति क्रमाप्त्या गुरोर्जपपूजादिक क्रमप्राप्त्या इत्यर्थः। अत्र गुरोः षष्ठी इत्यनेन गुरोः यादृशक्रमः आसादितः तया रीत्या गुरुः विद्यायां, ये विद्या अत्र सर्वापि विद्याः औपनिषद ब्रह्म विद्या एव सति। दहर विद्या, अव्यक्त प्रक्रिया, पंचकोश विवेकः, अवस्थात्रय विवेकः और किम शरीरत्रय विवेकः, पंचमहाभूत विवेकः, तो इत्यादीनि सर्वाणि ये विद्याः मतलब मधुब्राह्मणे यद् लिखितम्, अव्यक्त ब्राह्मणे यद् लिखितं, तत् सर्वं भगवता परमेश्वरेण यतोहि कालेन अनुष्ठात्रीणां हीयमान विवेक बुद्धि हेतुकेन तत्र सर्वं तत्सर्वं संकोचमेष्यति इति कृत्वा परमेश्वरेण तत्सर्वं आगमरूपेण तत्सर्वं निगुम्फितम्। तो आगमक्रमे यः दीक्षितः स अंजसैव वेदस्य एतासाम् उपासनानां फलम् अपि अंजसैव प्राप्नोति। कठब्राह्मणे भगवान् भाष्यकारः लिखति शर्मा महाभाग यत् ये तु इमाम् उपनिषद् ब्रह्मविद्यां स्वात्मा भेदेन अभ्युपगच्छन्तः सन्तः तेषां रोगादि तेषां संसार रोगादि दुःखान् नितरां घातयति निशातयति इति उपनिषत् उपनिपूर्वकं क्विबन्तस्य सदेर् एवं धातोः स्मरणात्। तो उपनिषद ब्रह्म विद्या एव आगमिका ब्रह्म विद्या। सत्यम् आचार्य, सत्यं। तत्र वारं वारं य एवं वेद, य एवं वेद इति वारं वारम् उच्चारितम्। अनुष्ठानातिरिक्तं ज्ञानमपि तत्र मूलमस्ति। तत्र राजगृहभोजनादिवत्। सत्यं। राजगृहभोजनादिवत् य एवं वेद तत्र एवं जानाति, अहं जानामि वेदाश्चत्वारः मां मत्कृते प्रयच्छतां, तन्न भवति। वेदः य एवं वेद, य एवं वेद अर्थात् य एवं उपासते। सत्यं। तो सर्वापि उपनिषद ब्रह्म विद्या स्वात्मार्थे अहमर्थे पर्यवसेयः आत्मलाभाय भवति। सत्यं, सत्यं। यतो हि जनानाम् अधिकार अर्थित्वादि वैकल्ये जाते तत्र विवेक बुद्धि हीयमान विवेक बुद्धि हेतुकेन वैदिके अधिकारः नावशिष्टः। अतएव भगवता परमेश्वरेण तासामेव विद्यानां यथा ये अस्माभिः यत् क्रियते श्रीचक्रस्य षोडश नित्यानाम् अर्चनादिकं क्रियते तत्सर्वं तैत्तिरीय ब्राह्मणे आसाम् उल्लेखः वर्तते। तो तत्र वैदिकाः पर्यायाः सन्ति। प्रपा पीति सिनीवा राकाकुः सिनीवाली ये षोडश नित्यानाम् अभिधानानि सन्ति, किन्तु तत्र सर्वेषाम् अधिकारः नास्ति। तत्र त्रिषु एव यस्य तृतीयं जन्म अभूत् वानप्रस्थ अत्र महाव्रतानन्तरं भवति औपनिषत् उपासनासु अधिकारः। अस्य कृते केचित् ये इदानीं तु उत्तरभारते तु केचन एव अवशिष्टाः, दक्षिणे केचित् सुशाखीयेषु तदनन्तरं गृहस्थानन्तरम् उत्पादितपुत्रवतां यस्य केशेषु सिताः केशः श्वेतः जातः तेषां कृते औपनिषत् संस्कारः भवति। महदुक्तं महद्व्रतं तदनन्तरम् औपनिषत् संस्कारः, तदनन्तरम् औपनिषत् ब्रह्मविद्या उपास्यते। श्रद्धा, तस्य श्रद्धा इत्यस्य व्याख्यानावसरे एवं प्रोक्तं। तपः श्रद्धे ये उपवसत्यरण्ये शान्ता विद्वांसः भैक्षचर्यं चरन्तः तेषामसौ विरजो ब्रह्मलोको न येषु जिह्मं अनृतं न माया। तो एवं गुरुक्रमात् प्राप्ता ब्रह्मविद्या। एकस्तु अयम् अस्य अर्थः गुरोः जप पूजादि क्रम प्राप्तः। गुरुणा यथा जप पूजादिकं क्रियते तथैव शिष्यं प्रति अपि इतः परं त्वया करणीयं, यथा मया क्रियते मम हृदयं व्रतं ते ददामि। एत ये व्रतं ये अस्य मन्त्रस्य ये मन्त्रः पठ्यते उपनयन दीक्षा इत्यादि समये, अस्य अयमेव अभिप्रायः, मम हृदयं व्रतं ते ददामि, मया एतावता अद्यावधिकं यत् अनुष्ठितं भगवतः यद्वा देव्याः वा यादृशी अर्चा पूजा जपहोमादिकं कृतम्, इतः परं त्वया अपि तथैव करणीयम्। क्रमाप्या गुरोर्जपपूजादिकं, तत्र गुरोः जपपूजादिकम्, अत्र गुरोः यथा पूजनं भवति, गुरोः गुरुपादुकायाः समर्चनं, पंचमुद्रा सुमुख सुवृत्त चतस्र मुदगर धेनु इत्यादि मुद्राणां प्रदर्शनपूर्वकं गुरवे याभिः मुद्राभिः गुरुभ्यः पंचोपचाराणि समर्प्यन्ते। सुमुखादिभिः सुमुख सुवृत्त चतस्र मुदगर धेनु गरुण इति गंध पुष्प धूप दीप गंधाक्ष गंध पुष्प धूप दीप नैवेद्यादीनि गुरवे समर्प्यन्ते। रक्त शक्तियुक्ताय गुरुः समर्च्यति, तत्र गुरोः भवति स्वात्मनिरूपण हेतवे। शिवतत्त्वं शास्त्रानुसारं यद्वा शास्त्राणाम् आगम सम्मतं व्याख्यानं भवति गुरोः मुखारविन्दात्। तो गुरुः भवति स्वात्मनिरूपण हेतुः। परमगुरुः गुरोरपि गुरुर्भवति स्वच्छ प्रकाश विमर्श हेतवे। गुरुणा यत् उपदिष्टं तत् स्वयं स्वात्मनि तत् किम् आत्मन्येव आत्मानम् अनुपश्येत, तो एवम् आत्मन्येव आत्मानम् अनुपश्येत इति अस्य कृते बलं प्राप्यते परमगुरूणां सपर्यया। परमेष्टगुरूणां सपर्यया किं प्राप्यते? स्वात्मा राम पंजर विलीन तेजसे परम गुरवे नमः। गुरु परमगुरु परमेष्ट गुरवे नमः। परमेष्ट गुरुः भवति स्वात्मा राम पंजर विलीन तेजसा, अर्थात् प्रपञ्चो परमगुरु दृष्ट्या किं भवति? प्रपञ्चो यदि विद्येत निवर्तेत न संशय माया मात्रमिदं सर्वम् अद्वैतं परमार्थतः। ये परमगुरोः दृष्टिर्भवति। शिष्यः अपि परमगुरोः आराधकः सन् तादृशम् एव भावयति आत्मानं निष्प्रपञ्चं प्रपञ्चातीतम् अध्वातीतो भवेत् शिवः। गुरुः शिवरूपेण गुरुः अध्वातीतः भवति, अतएव शिष्यः अपि अध्वातीतः स्वात्मानं प्रत्यभिज्ञातुं समर्थः जायते। गुरुक्रमः द्विप्रकारः। एकस्तु गुरुक्रमः किं? गुरोः जपपूजादि क्रम प्राप्त्या गुरोः सकाशात् गुरोः तत्र क्वचित् वाक्यशेषत्वेन गुरोः अत्र गुरोः सकाशात् इत्यपि अस्य संगतिः लगति किम्? गुरोः सकाशात् गुरोर् जपपूजादिक क्रम प्राप्त्या गुरुक्रमेण जपपूजादिकं यत् प्राप्यते तत्र सहार्थे तृतीया गुरोज प्राप्त्या इत्यर्थः। विहिताभिषेक युञ्जीत योगांश गुरूपदिष्टान् अत्र गुरोः उक्त्या केवलम् उक्ततया न फलकांक्षया इत्यर्थः। गुरु ये आरंभ एव तत्र फलादीनां फलाभिसन्धि सहितं किमपि न विधेयं। फलाभिसन्धिरहिता गुरोः वाक्यं प्रमाणीकुर्वन् गुरुणा यदुपदिष्टं तदेव करोमि इति मत्वा अनुष्ठानादिकं विधेयम्। अच्छा जी, बॉबी भट्ट जी। जी स्वामी चरण। ये प्रपंच अस्य क्रम प्रयोग क्रम दीपिका तो ये तद्दिनं पठितम् अस्माभिः हकार सकार रकार ऐंकार जी। अस्य संग्रहश्लोकः वर्तते। एकैकं यदि वा पृथक् यद्वा स्थितं व्युत्क्रमात् सव्यञ्जना व्यञ्जनं। तो तत्र वाग्भव मन्त्रं हकार सकार रकार ऐंकार अस्य साधनविधि फलम् अधीतमस्माभिः। कामराज मंत्रम हकार सकार लकार ककार लकार और हृलेखा। अस्य साधना अत्र निष्कीलम् और सकीलं द्विप्रकारः वर्तते। अर्थात् सकीलं ककार लकार रहितं तृतीयं भवति, तद् भवति एकस्तु पृथक् पृथक् वर्तते, हकार सकार लकार पूर्णाक्षराणि सन्ति, और क्वचित् हकार सकार ककार लकार इति सर्वेषां सर्वेपि हलन्ताः सन्ति। अत एव एकवारम् एव एषाम् उच्चारणं स्यात्। तो अस्यापि अस्माभिः प्रयोगानुष्ठानादिक्रमः प्रयोगविधिः अस्माभिः अधीतं। 39तमः श्लोकः तु जातः स्वामिचरणः, अद्य 40 श्लोकः वर्तते। 40 जी। योने परिभ्रमितकुण्डलिरूपिणीं तां रक्तामृतद्रवमुचा निज तेजसैव व्योमस्थलं सकलमप्यभिपूर्य तस्मिन् आवेशमंशुवशयेत् वनिता नरांश्च। योनेः अत्र अन्त्यबीजस्य साधनम्। अन्त्यबीजः किम्? अन्त्यबीजं हकार सकार रकार औकारः। यद्वा अन्त्यबीजं भवति, अन्त्यबीजं हकार सकार रकार औकारः, क्वचित् सानुस्वारः वर्तते। तो प्रायशः अत्र यत्र दक्षिणामूर्ति ऋषिः तत्र भवति विसर्गः, यत्र हयग्रीव ऋषिः तत्र भवति अनुस्वारः, यत्र दक्षिणामूर्ति ऋषिः हयग्रीव ऋषिः तत्र अनुस्वारः विसर्गश्च, यत्र हयग्रीव ऋषिः तत्र केवलं विसर्गमात्रम्। सम्प्रदायक्रमेण भवति अनुस्वार विसर्गः उभयोश्च संयोगः। मूर्ध्नो द्वादशान्तो दितशशधरबिम्बस्थयोनौ स्फुरन्तं संवीतं व्यापकार्णैर्धवलरुचिमकारस्थितं बीजमन्त्यम्। अत्र मकारस्थितम् इत्यस्य अर्थः अकार अकारे वाग्भवम्, उकारे मध्यम कामबीजम् और मकारे शक्तिबीजम्, एवमेव अस्य अर्थः स्फुरति। यद्वा मकारस्थितं बीजमन्त्यम्, अति बीजमन्त्यं मकारस्थितम् इत्यनेन सानुस्वारः अपि केषाञ्चित् मते गृह्यते। यद् मकारो मोनुस्वारः इति सूत्रेण रामसरायजी सन्ति किं मोनुस्वारः, अनुस्वारः मकारः अपि भवति न वा? मोनुस्वारः इत्यस्य किं वर्तते वृत्तिः स्मर्यते केनचित्? मान्तस्य पदस्य अनुस्वारो हलि। मान्तस्य पदस्य अनुस्वारो हलि अर्धं भवति तत्र हल् मकारः, हलन्तमकार एव अनुस्वारः। सत्यम्, एवमेव। तो अत्र ये केचित्सु तत्र देशभाषानुरोधेन तत्र नासिकः गकारः इत्युच्यते, ऐङ्ग ऐङ्ग इति अशुद्धं जपन्ति, ऐङ्ग इति उच्यते, गकारः गकारान्तं क ख ग घ ङ गकारस्य अन्तिमो वर्णः, तत्तु अशुद्धं भवति। अर्धमकार एव तावत् स्यात्। तो अर्धमकार एव मन्ये अत्र मकारपदेन अत्र अभिप्रेतं। मकारस्थितं बीजमन्त्यं ध्यात्वा सारस्वताच्छामृत मृतजललुलितं दिव्यकाव्यादिकर्ता नित्यं क्रीडापमृत्यु ग्रहदुरितविकारान् निहत्याशु मन्त्रि। क्रीडादिकं ग्रह ग्रह क्रीडा अपमृत्युः ग्रह दुरित अपमृत्यु ग्रह दुरित विकारान् मन्त्री आशु निर्दहति। तस्य तृतीय तार्तीय शक्तिबीजस्य अस्य बाडवबीज इत्यपि नाम भवति। शूलं त्रिशूलम् अस्य बहवः पर्यायैकस्य बीजमन्त्रस्य बहवः पर्यायाः सन्ति। तत् बीजनिघण्टु इति ग्रन्थे तो अस्य तार्तीयस्य बीजस्य अयमेव फलम्। इदानीं योनिचक्रे योनि परिभ्रमितकुण्डलिरूपिणीं तां रक्तामृतद्रवमुचा निजतेजसैव व्योमस्थलं सकलमप्यभिपूर्य तस्मिन् आवेशमंशुवशैर्वनिताननाश्च। योनि त्रिकोणान्तर्गतं, त्रिकोणेः अभ्यन्तरे आदौ मूलाधारे भवति चतुर्दलपद्मं, तस्य मध्ये कर्णिका भवति। तस्मिन् कर्णिकायाः अभ्यन्तरे कुण्डलिनी रूपेण स्थिता भगवती। ये मूलाधार विश्रान्तिस्थलं भवति वाममार्गे, विश्रान्तिस्थलं भवति सहस्रारं, विश्रान्तिस्थलं भवति दक्षिणमार्गे। और कौलमार्गे एक गुह्यमार्गं वर्तते काश्मीरकानां, तत्र भवति स्वाधिष्ठानं विश्रान्तिस्थानं। यत् षट्पत्रं कमलमुदितं तस्य या कर्णिकाख्या, तो षट्दलं पद्मं भवति स्वाधिष्ठानचक्रे। तस्मिन्नन्तः प्रथितमुदरे यत्तदोङ्कारपीठम्, तो द्युमणि नियताभः, तस्मिन् द्युमणिः सूर्यसदृशः प्रकाशः भवति, तस्मिन् भवति त्रिकोणं, त्रिकोणस्य अभ्यन्तरे ओङ्कारपीठम्, ओङ्कारपीठस्य अभ्यन्तरे अर्थात् अनुनाद नाद नादान्त बिन्दु नाद नादात् परतरा भगवती, तस्मिन्नन्तः प्रथितमुदरे श्यामाकारां सकलजननीं सन्ततं भावय प्रथितमुरे यत्तदोङ्कारपीठं तस्मिन्नन्तः कुचभरणतां कुण्डलीतः प्रवृत्ताम्। तो येषां दैनिक आहनिकादौ कुण्डली मूलाधारात् मूलाधारम् आरभ्य सहस्रारपर्यन्तं स्थाप्यते और तदनन्तरं मूलाधारे पुनः विश्रान्तिस्थानं भवति। तावदेभ्यः कुलाचाराः पाल्यन्ते, तत्र तर्पण इत्यादिषु बाह्यार्चनादौ इमे निरताः भवन्ति यावदायु, और अन्तिमे समये एतेषां मोक्षः भवति। एभ्यः कुण्डलिनी शक्तिः यदानीम् इमे आसन्नाः मरणासन्नाः तदानीमेव भ्रूमध्यपर्यन्तं सहस्रारे वा उत्थाप्य तत्र मुक्ताः भवन्ति। तो एवं त्रिस्थानेषु भवति विश्रामस्थानं। समयिनां सहस्रारे, कौलानां वाममार्गे मूलाधारे और गुह्याचारे कौलाचारे स्वाधिष्ठाने। तो तत्र योनेः परिभ्रमित कुंडलिनी रूपिणीं तां रक्तामृत अवमुचा निज तेजसा एव सकलं व्योमस्थलं परिपूर्य व्योमस्थजलं सकलम् अपि अभिपूर्य तस्मिन् वनिताः नरान् च आवेश्य मंक्षु वशयेत। अस्य स्वाधिष्ठाने साध्यचिन्तनं विधाय गुह्यस्थितां वामदनस्य बीजं जवारुणं रक्तसुधां स्रवन्तं विचिन्त्य तस्मिन् विनिवेश्य साध्यं वशीकरत्येव विदग्धलोकः। एवं स्वाधिष्ठानचक्रे ये गुह्यस्थितम् इति अत्र गुह्येन्द्रिय इत्यनेन स्वाधिष्ठानम् एव तत्र अभिप्रेतम्। स्वाधिष्ठाने वशीकरणं, स्वाधिष्ठाने साध्यं विचिन्त्य अस्य मन्त्रस्य अनुष्ठानेन वश्यं भवति, राजवश्यं भवति। चित्ताम्बुजे देवी चिन्तनम् अनयं बीजमथेन्दुकुन्द विशदं सञ्चिन्त्य चित्ताम्बुजे तद्धूतां धृतपुस्तकाक्षवलयां देवीं मोहस्तनमुखात् उद्यन्तं निखिलाक्षरं निजमुखे नानारतस्रोतसां निर्यान्तं च निरस्त संसृतिभयो भूया स वाग्वल्लभः। मूलाधारे स्वाधिष्ठाने यदानीं क्रियते, स्वाधिष्ठाने चिन्तनेन स अतीव वाग्मी और अतीव किं भवति, वाग्वल्लभः, वाचां वाचस्पतिरिवापरः जायते। हृदय कमले ध्यायन्ति ये त्वां पाण्डुर पण्डरीक पटल स्पष्टाभिराम प्रभमेतो सहस्रार चक्रेषां ध्यानं देव्याः भिन्नानां भिन्न भिन्न ध्यानानां तत्तच्चक्रेषु ध्यानं विधाय तत् अस्य फलानि भवन्ति, काम्यानि अपि भवन्ति। अर्थात् अस्य को अर्थः, तो सर्वत्र निष्काम एव सर्वत्र स्यात् तो नहीं। निष्काम यदि कश्चित् ऐहिकम् अपि साधितुम् इच्छेत् चेत् तो तर्हि अपि भगवत्या एव आश्रयः विधेयः। तत्र वश्यादीनां कृते कश्चित् कश्चित् देवताविशेषम् अन्य उपायान्तराणि न समाश्रयेत्, किन्तु भगवत्या आराधनया एव सर्वं पश्येत्। एवं षट्चक्रेषु कस्मिंश्चित् चक्रे कस्मिंश्चक्रे कस्य कीदृशं ध्यात्वा किं फलं भवति इति आगमशास्त्रे असकृत् तत्र बहुविधं निरूपितं। मूलाधारे भूमिलाभः भवति, स्वाधिष्ठाने योगी जलात् उपरि जले कदानीमपि न निमज्जते, जलम् उत्तरति। स्वाधिष्ठाने और मणिपूरके अपि बहु विभवः योगिना प्राप्यते, यस्य मणिपूरे स्थितिर्भवति योगिनः स अतीवाढ्यः जायते। हृदयकमले यथा योगी किं भवति, हृदयकमले अतीव वाग्मी, स अत्यधिकः धुरन्धरः विद्वान् जायते। समुन्मीलित संवित कमलं करन्दैकरसिकः भजे हंसद्वन्द्वं। हंसद्वन्द्वं, हंस और राजहंस उभयोः संवादात्मकम् एव अष्टादश विद्यास्थानानि भवन्ति। यः अनाहत चक्रे नाद श्रवणादि विधौ देवीम् आराधते स अतीव धुरन्धरः पण्डितः जायते। एवं गूढविज्ञानं रहस्यागमानां ज्ञाता भवति स्वाधिष्ठाने चिन्तनेन, आज्ञाचक्रे चिन्तनेन प्रतिहत आज्ञा सिद्धिर्भवति और एवं सहस्रारि चिन्तनेन मोक्षः भवति। तो भगवत्याः तत्तत् चक्रेषु तत्तत् अनुरूपं ध्यात्वा भगवत्याः किं भवति, अनुरूपं फलं भवति। तो ऐहिकार्थम् अपि भगवती एव, भवो वा मोक्षो वा भवतु भवतीमेव भजताम्। भवार्थम् ऐहिकार्थम् अपि और परमार्थाय अपि सर्वेभ्यः भगवती एव सेवनीया। तो अद्य 7:30 जातम्, अद्य एतावता विरमिष्यामः। ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय गुरवे बुद्धिसाक्षिणे। ओम नमः शिवाय सततं पंचकृत्य। ओम नमः शिवाय। ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने। ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घनस्वात्म परमार्थाववास। स्वामी। नारायण प्रणाम स्वामी जी। प्रणम्यन्ते स्वामी पाद श्री चरणे। नारायण नारायण प्रणमन्ते स्वामी। ओम नमो नारायण स्वामी पद। नारायण नारायण। तस्य शोधनं क्रियते स्वामी पदः। मया ये सर्वोपरि न यत् मया चित्रं प्रेषितं तदैव तत्र प्रकाशनीयम्। जी जी स्वामी पद तदेव क्रियते। सर्वोपरि करपात्र स्वामी चरणां पूजा तर्हि एव मया उपरि ये श्लोकं कुत्रापि तदुपासनं व्यसनिता हे देवी जी स्वामी पद मा शाम्यतु इति परिष्टा तदा तदा तद तदा स्थानं नोपलभ्यते, यथा क्रमं न कर्तुं शक्यते स्वामी पद। एकस्मिन् कोणे करपात्रस्वामिनाम् अपरस्मिन् कोणे माधवास्वामिनाम्। नैव नैव उपरि उपरि सर्वोपरि करपात्रस्वामिनां तस्य धस्तात् माधवाश्रम स्वामिचरणानां तस्य सर्वार्थः अस्मदादीनाम्। एकस्मिन् कोणे और चित्रं समीचीनं नास्ति, मनोहरं नास्ति। तदेव तद् सङ्कुचितं किमपि पद इदानीं विषयते करोति करोति यदापि स्यात् चित्रे इति स्थाने केवलं श्रीचक्रम् एव तावत् जी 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 श्रीचक्रस्यैव तावत् तत्र मुद्रणं क्रियते। अन्यत् तु समीचीनम्, अन्यत् सर्वं समीचीनं चलति। क्रियते भवन्तं साक्षात् करिष्यामि स्वामी। अच्छा, और ये यत् ये भवता तत्र संशोध्य एव तत् परानन्दमण्डली इत्यस्य उद्देश्य इत्यादिकं बैला तत् सर्वं समीचीनं, तत्तु समीचीनं प्रतीयते। तस्मिन् काचित् त्रुटिः स्यात् चेत् तद् भवता स्वपार्श्वात् स्वयम् एव संशोध्यते। जी स्वामी पद क्रियते स्वामी पद। ओम नमो नारायण स्वामी पद। नारायण।